ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಆಯುಷ್ಮಾನ್ ಯೋಗದ ಭಾನುವಾರ. ಈಗ ಧನುರ್ಮಾಸ ನಡೆಯುತ್ತಿರುವುದರಿಂದ ನಾನು ಈ ಭಾನುವಾರ ಸೂರ್ಯನಾರಾಯಣ ದೇವರ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇನೆ. ಈ ಮಂತ್ರವನ್ನು ಸಾಕ್ಷಾತ್ ಶಿವದೇವರೇ ಹೇಳಿರುವುದು. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಸರ್ವ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಸರ್ವ ಪಾಪ ನಾಶವಾಗುತ್ತದೆ, ಅಭೀಷ್ಟ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಆರೋಗ್ಯ ರಕ್ಷಣೆಯಾಗುತ್ತದೆ. ಆಯುಷ್ಮಾನ್ ಯೋಗದಿಂದ ದೀರ್ಘಾಯುಷ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಇವತ್ತು ಸೌಭಾಗ್ಯ ಯೋಗವೂ ಇರುವುದರಿಂದ ಸುಖ ಸೌಭಾಗ್ಯ ವೃದ್ಧಿಯಾಗ್ತದೆ. ಇವತ್ತು ಸೂರ್ಯದೇವರಿಗೆ ಜಲಾರ್ಪಣೆ ಮಾಡುವಾಗ ಓಂ ಸೂರ್ಯನಾರಾಯಣಾಯ ನಮಃ ಅಂತ 7 ಬಾರಿ ಹೇಳಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಧನುರ್ಮಾಸದ ಇನ್ನೊಂದು ಹೆಸರೇನು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ, ಶೂನ್ಯ ಮಾಸ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಗಿರಿಜಾ. ಗಿರಿಜಾ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಸೂರ್ಯದೇವರ ರಥದಲ್ಲಿ ಎಷ್ಟು ಕುದುರೆಗಳಿವೆ? A 6, B 7, C 8, D 9. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶಿವಪ್ರೋಕ್ತ ಸೂರ್ಯ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಸೂರ್ಯನಾರಾಯಣಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಏಕಚಕ್ರರಥೋ ಯಸ್ಯ ದಿವ್ಯಃ ಕನಕಭೂಷಿತಃ ಏತತ್ ಸ್ತೋತ್ರಂ ಶಿವಪ್ರೋಕ್ತಂ ಸರ್ವಸಿದ್ಧಿಕರಂ ಪರಂ ಸರ್ವಸಂಪತ್ಕರಂ ಚೈವ ಸರ್ವಾಭೀಷ್ಟಪ್ರದಾಯಕಂ. ಓಂ ಶ್ರೀ ಸೂರ್ಯದೇವಾಯ ನಮಃ. ಏಕಚಕ್ರರಥೋ ಯಸ್ಯ ದಿವ್ಯಃ ಕನಕಭೂಷಿತಃ ಏತತ್ ಸ್ತೋತ್ರಂ ಶಿವಪ್ರೋಕ್ತಂ ಸರ್ವಸಿದ್ಧಿಕರಂ ಪರಂ ಸರ್ವಸಂಪತ್ಕರಂ ಚೈವ ಸರ್ವಾಭೀಷ್ಟಪ್ರದಾಯಕಂ. ಓಂ ಶ್ರೀ ಸೂರ್ಯದೇವಾಯ ನಮಃ. ಏಕಚಕ್ರರಥೋ ಯಸ್ಯ ದಿವ್ಯಃ ಕನಕಭೂಷಿತಃ ಏತತ್ ಸ್ತೋತ್ರಂ ಶಿವಪ್ರೋಕ್ತಂ ಸರ್ವಸಿದ್ಧಿಕರಂ ಪರಂ ಸರ್ವಸಂಪತ್ಕರಂ ಚೈವ ಸರ್ವಾಭೀಷ್ಟಪ್ರದಾಯಕಂ. ಓಂ ಶ್ರೀ ಸೂರ್ಯದೇವಾಯ ನಮಃ. ಏಕಚಕ್ರರಥೋ ಯಸ್ಯ ದಿವ್ಯಃ ಕನಕಭೂಷಿತಃ ಏತತ್ ಸ್ತೋತ್ರಂ ಶಿವಪ್ರೋಕ್ತಂ ಸರ್ವಸಿದ್ಧಿಕರಂ ಪರಂ ಸರ್ವಸಂಪತ್ಕರಂ ಚೈವ ಸರ್ವಾಭೀಷ್ಟಪ್ರದಾಯಕಂ. ಓಂ ಶ್ರೀ ಸೂರ್ಯದೇವಾಯ ನಮಃ. ಏಕಚಕ್ರರಥೋ ಯಸ್ಯ ದಿವ್ಯಃ ಕನಕಭೂಷಿತಃ ಏತತ್ ಸ್ತೋತ್ರಂ ಶಿವಪ್ರೋಕ್ತಂ ಸರ್ವಸಿದ್ಧಿಕರಂ ಪರಂ ಸರ್ವಸಂಪತ್ಕರಂ ಚೈವ ಸರ್ವಾಭೀಷ್ಟಪ್ರದಾಯಕಂ. ಓಂ ಶ್ರೀ ಸೂರ್ಯದೇವಾಯ ನಮಃ. ಏಕಚಕ್ರರಥೋ ಯಸ್ಯ ದಿವ್ಯಃ ಕನಕಭೂಷಿತಃ ಏತತ್ ಸ್ತೋತ್ರಂ ಶಿವಪ್ರೋಕ್ತಂ ಸರ್ವಸಿದ್ಧಿಕರಂ ಪರಂ ಸರ್ವಸಂಪತ್ಕರಂ ಚೈವ ಸರ್ವಾಭೀಷ್ಟಪ್ರದಾಯಕಂ. ಓಂ ಶ್ರೀ ಸೂರ್ಯದೇವಾಯ ನಮಃ. ಏಕಚಕ್ರರಥೋ ಯಸ್ಯ ದಿವ್ಯಃ ಕನಕಭೂಷಿತಃ ಏತತ್ ಸ್ತೋತ್ರಂ ಶಿವಪ್ರೋಕ್ತಂ ಸರ್ವಸಿದ್ಧಿಕರಂ ಪರಂ ಸರ್ವಸಂಪತ್ಕರಂ ಚೈವ ಸರ್ವಾಭೀಷ್ಟಪ್ರದಾಯಕಂ. ಓಂ ಶ್ರೀ ಸೂರ್ಯದೇವಾಯ ನಮಃ. ಏಕಚಕ್ರರಥೋ ಯಸ್ಯ ದಿವ್ಯಃ ಕನಕಭೂಷಿತಃ ಏತತ್ ಸ್ತೋತ್ರಂ ಶಿವಪ್ರೋಕ್ತಂ ಸರ್ವಸಿದ್ಧಿಕರಂ ಪರಂ ಸರ್ವಸಂಪತ್ಕರಂ ಚೈವ ಸರ್ವಾಭೀಷ್ಟಪ್ರದಾಯಕಂ. ಓಂ ಶ್ರೀ ಸೂರ್ಯದೇವಾಯ ನಮಃ. ಏಕಚಕ್ರರಥೋ ಯಸ್ಯ ದಿವ್ಯಃ ಕನಕಭೂಷಿತಃ ಏತತ್ ಸ್ತೋತ್ರಂ ಶಿವಪ್ರೋಕ್ತಂ ಸರ್ವಸಿದ್ಧಿಕರಂ ಪರಂ. सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः। एकचक्ररथो यस्य दिव्यः कनकभूषितः। एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ॐ श्री सूर्यदेवाय नमः।